श्रीयंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम्। नानारत्नसमायुक्ता कुण्डलादिविराजितम्। द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम्। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम्। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराजकृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम्। नानारत्नसमायुक्ता कुण्डलादिविराजितम्। द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम्। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम्। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं
यशोर्थी लभते यशः विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराज कृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम् श्रीमारुतात्मसंभूतं विद्युत्काञ्चनसन्निभम् नानारत्नसमायुक्ता कुण्डलादिविराजितम् द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम् वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराज कृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम् श्रीमारुतात्मसंभूतं विद्युत्काञ्चनसन्निभम् नानारत्नसमायुक्ता कुण्डलादिविराजितम् द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम् वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः
पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराजकृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम् श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम् नानारत्नसमायुक्त कुण्डलादिविराजितम् द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम् वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराजकृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम् श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम् नानारत्नसमायुक्त
कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराजकृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम् श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम् नानारत्नसमायुक्त कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्।
श्री व्यासराजकृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम्। नानारत्नसमायुक्ता कुण्डलादिविराजितम्। द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम्। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम्। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराजकृत यंत्रोद्धारक हनुमत स्तोत्रम्। श्री यंत्रोद्धारक हनुमान स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम्। नानारत्नसमायुक्ता कुण्डलादिविराजितम्। द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम्। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम्। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः।
वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र संदेहं स याति नरकं ध्रुवम्। श्री व्यासराज कृत यंत्रोद्धारक हनुमत स्तोत्रम्।